श्रीपाद श्रीवल्लभ त्वं सदैव श्रीअनन्तास्मान् पाहि देवाधिदेव भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टात् उद्धरास्मान् नमस्ते त्वं नो माता त्वं पिता कोऽधिपस्त्वं त्राता योगक्षेमगुरुत्सद्गुरुस्वम् त्वं सर्वस्वं नौ प्रभो विश्वभूते घोरात् कष्टात् उद्धरास्मान् नमस्ते पापं तापं व्याधिमाधिं च दैन्यम् विहितिलेशं भवं हराशूद्वदन्यं त्रातारं नो भिक्षैषास्तजूर्ते घोरात् कष्टादुत्तरास्मान् नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वतो देव त्वं शरण्यो भवतः धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाख्यानन्दभूते घोरात् कष्टादुद्धरास्मान् नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियतो भक्त्या सच्चिदत्तप्रियोद्भवेत् इति श्रीमद्वासुदेवानन्दसरस्वती स्वामी विरचितं घोरकष्टोद्धरणसूत्रं सम्पूर्ण अनसूयो त्रिसम्भूतो दत्तात्रेयोदिगम्बर स्मर्तृगामी स्वभक्तानाम् उद्धरता भव सङ्कटात्।